हरिः ॐ हरिः ॐ ओङ्काररूपं त्रयमिति च परं यत्स्वरूपं तुरीयं त्रैगुण्यातीतलीलं कलयति मनसस्तेजसिन्धुरभूतं योगीन्द्रा ब्रह्मरन्ध्रे सकलगुणमयं श्रीहरेन्द्रेण संगं गं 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 गणेशं गजमुखमभितो व्यापकं चिन्तयन्ति। ॐ गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ॐ कृष्णं कमलपत्राक्षं पुण्यश्रवणकीर्तनं वासुदेवं जगद्गुरुं नौमि नारायणं हरिम्। ॐ कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाथाय लक्ष्मणीशाय नमो वेदान्तवेदिने। ॐ सारथ्यमर्जुनस्याधौ कुर्वन् गीतामृतं ददौ लोकत्रयोपकाराय तस्मै कृष्णात्मने नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णौ वन्दे जगद्गुरुम्। इति श्रीकृष्णपरब्रह्मणे नमः। श्रीगीताध्यानम्। ॐ संसारसागरं घोरं तत्त्वमीक्षते यो नरः गीतानामं समासाद्य पारं याति सुखेन सह। इहों गीता कल्पतरुं वदे भगवता कृष्णेन संरोपितं वेदव्यासवर्धितं श्रुतिशिरोबीजं प्रबोधाङ्कुरं नानाशस्त्ररहस्यस्यैकमरदीक्षान्ति प्रमाणाङ्कितं कृष्णाङ्घ्रिद्वयभक्तिपुष्पं सुरभिर्मोक्षप्रदं ज्ञानिनाम्। ॐ पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवती अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्धामि भगवद्गीते भवद्वेषिणीम्। ॐ अधरुष्यादिन्यासः। ॐ अस्य श्रीभगवद्गीता सहस्रमहामन्त्रस्य श्रीव्यासव्यासो भगवान् ऋषिः अनुष्ठाप्यन्दः श्रीकृष्णपरमात्मा देवता अशोच्यानन्वशोतस्ममितबीजं सर्वधर्मान् परित्यज्य मामेकं शरणं प्रसीद शक्तिः अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचीति कीलकं मत्सित् सर्वदुर्गाणि मत्प्रसादात् तरिष्यति। कवचं किरीटनं गदनं चक्रस्त वेद्यस्त्रम् अनादिमध्यान्तमनन्तवीर्यमिति ध्यानं ज्ञानयज्ञानभगवदाराधनार्थे श्रीकृष्णपरमात्मप्रीत्यर्थे विश्वस्यान्त्यर्थे समाजस्यान्त्यर्थे समस्त भक्तकोटि शिष्यकोटि स्यान्त्यर्थे गीतापारायणे जपे विनियोगः। इति ऋष्यादिन्यासः अधकरन्यासः। नयनं चिन्धन्ति शस्त्राणि नयनं धाति पावकः इति अङ्गुष्ठाभ्यां नमः। न चयनं क्रीडयन्त्योपो न शोषयति मारुतः इति दर्धनेभ्यां नमः। अर्धेभ्यो यमदाभ्यो यमक्रेभ्यो शोषयेव च इति मध्यमाभ्यां नमः। नित्यं सर्वगतः सकलपृष्ठाभ्यां नमः। इति अनहृदयादिन्यासः। नयनं चिन्धन्ति शस्त्राणि नयनं धाति पावकः इति हृदयाय नमः। न चैनं क्रीडयन्त्यापो न शोषयति मारुतः
शिरसे स्वाहा न चैनं क्लेदयन्त्योपो न तोषयति मारुतः इति शिरसे स्वाहा ओम श्री कृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता प्रथमोऽध्यायः अर्जुनविषादयोगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकः पाण्डवस्यैव किमकुर्वत सञ्जय। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत्। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। सैतान् पाण्डुपुत्राणमाचार्यमहतीं च मो यूढं द्रौपदपुत्रेण तव शिष्येण धीमता। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। अद्यसूरा महेश्वास भीमार्जुन समायुधि युधानो विराटस्य ध्रुवदस्य महारथः। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। दुष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् कुन्तिभोजस्य शैब्यस्य नरपुङ्गवः। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। युधामन्युश्च विक्रान्ता उत्तमौजाश्च वीर्यवान् भद्रं द्रोणस्य सर्व एव महारथः। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। अस्माकं तु विशिष्टाय तान्निबोधद्विजोत्तमा नायका मम सैन्यस्य सञ्जातं तान् ब्रवीमि ते। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। भवान् भीष्मश्च कर्णश्च कृपश्च समितिर्जयः श्रद्धामलकर्णस्य सौमदत्तिस्तनैव च। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। अन्ये च बहवः शूरा मदर्त्यक्षजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। पर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् पर्याप्तं चिरमेतेषां बलं वेमाभिरक्षितम्। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। अयनेषु सर्वेषु यदा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। अस्य सञ्जनयन् हर्षं कुरु वृद्धः पितामहः महाराजं व्यनद्वच्चैव शङ्खं दद्मौ प्रदापवान्। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। ततः भैर्यश्च पणवानकगोमुखाः सहसैवाभ्य अनन्तश्च तस्यब्दत्सुमनो भवत्। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। ततस्यैर्युक्ते महतिश्चन्दने स्थितौ माधवो पाण्डवश्चैव दिव्यौ शङ्खौ प्रणद्मतो। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः औरं दद्मौ महाशङ्खं भीमकर्णावृकोदरः। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। विजयं राजा कुन्तीपुत्रो युधिष्ठिरः पुरस्तः देवस्य सुघोषमणिपुष्पकौ। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। अस्य परमेश्वरशिखण्डी च महारथः कृष्णद्युम्नो विराटस्य सात्विकिश्च पराजितः। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु शङ्खं दद्मौ प्रदप्पो। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। घोषोद्धातराष्ट्राणां हृदयानि व्यदारयत्तु नभश्च पृथिवीं चैव तुङ्गो व्यनुनादयन्। ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः। अवस्थितां दृष्ट्वा धातराष्ट्रान् कपिध्वजः निवृत्य
युक्ते शस्त्र संपाते तदुद्यम्य पांडव ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః ऋषिकेशं तदा वाक्यमिदमाह महीपते अर्जुन उवाच यनयोरुभयोर्मध्ये कथं स्थापयाम्यच्युत ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః देवदेवता निरीक्षेऽहं योद्धुकामानवस्थितान् ऐन्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః वर्तमानानवेक्षेऽहं ये तेऽत्र समागताः आत्मराष्ट्रस्य दुर्बुद्धे युद्धे प्रीतिकेशवः ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః सञ्जय उवाच एवमुक्त्वा ऋषिकेशो गुणाकेशेन भारत ज्ञानयोरुभयोर्मध्ये कथं प्रापेरधोत्तमम् ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః भीष्मद्रोण प्रमुखता सर्वेषां च महीक्षिता उवाच पार्थ पश्येतां समवेतं कुरुनिते ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః पश्चास्थितान् पार्थः पितॄणद पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीन् तथा ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః वज्रांशुरुपश्चैव सेनयोरुभयोरपि अहं समीकृत कौन्तेय सर्वान् बन्धूनवस्थितान् ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః कृपया परया विष्णो विषीदन्निदमब्रवीत्तु अर्जुन उवाच कृष्णं स्वजनं कृष्णं युयुत्वं समुपस्थितम् ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః सीदन्ति मम गात्राणि मुखं च परिशुष्यति देवदुश्च शरीरे मे रोमहर्षस्य जायते ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః गाण्डीवं संसदे हस्तातक्षैव परिदह्यते न च शक्नोमि वक्तातुं प्रभतीव च मे मनः ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః विनित्तान च पश्यामि विपरीतानि केशव न च श्रेयो न पश्यामि हत्वा स्वजनमाहवे ఓం నమో భగవతే వాసుదేవాయ స్వాహ यत्प्रत्येते न पश्यन्ति लोभो वासचेतसः दुरक्षयं कृतं दोषं मित्रदोहे पातकम् ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुम् दुरक्षयत् कृतं दोषं श्याणां जनार्दन नरके नियतं वासो भवतीत्यनुसुश्रुमाम् ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః अहोबत महत्पापं कर्तुं व्यवसिता वयम् यद्राज्य सुखलोभेनां हन्तुं स्वजनमुद्यता ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః यदि मामप्रतीकारमशस्त्रं शस्त्रपाणयः अन्तरान्तरणे अन्युः तन्मे क्षेमतरं भवेत् ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थमुपाविशत्तु विसृज्य च ससिनं चापं शोकसंविघ्नमानसः ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః ॐ इति श्रीमद्भगवद्गीतासूपनिषत्सु ఇది తీసుకో. ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुन ఇద్దరూ పట్టుకొని ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః జై బోలో శ్రీకృష్ణ పరమాత్మకు జై బోలో శ్రీకృష్ణ పరమాత్మకు జై సీతామాతకు జై త్రియోధ్యాయः ప్రారంభः श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः ఓం నమో భగవతే వాసుదేవాయ స్వాహ వాసుదేవాయ నమః विज्ञानयोगो नाम सप्तमोऽध्यायः పూర్ణావధికరస్య నమో భగవతే వాసుదేవాయ స్వాహ
स्वाहा वासुदेवाय नमो नमः जय बोलो श्री कृष्ण परमात्मा को षोडशोऽध्यायः प्रारम्भः ओम श्री कृष्ण परब्रह्मणे नमः श्रीमद्भगवद्गीता षोडशोऽध्यायः दैवासुर संपद्विभागयोगः भगवान् वाच अभयं सत्त्व संसिद्धिः ज्ञानयोग व्यवस्थितिः ध्यानं ध्यानत्ययज्ञश्च स्वाध्यायस्तपाठ्यवम् ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः अहिंसा सत्यमक्रोधश्चागश्चान्तिरपैश्वरो दया भूतेऽग्नियोरुप्यं माधवं धीरचापलम् ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः तेजक्षमा धृतिः संजा मद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः दम्भोदत्पोऽभिमानश्च क्रोधः पारिष्यदेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरे ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः दैवी सम्पद्विमोक्षाय निबन्धाय श्रीमता वासुषत्सम्पदं दैवीम् अभिजातस्य भारत पाण्डव ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः सर्वोत सर्गमुलादेस्मिन् दैवासुरेव च दैवो विस्तरशप्रोक्तः आसुरं पाथमेव ज्ञो ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः प्रवृत्तं च निवृत्तं च जनानविदुरासुराः असंशं नाख्यनाब्दोलिं न तथ्यं चेत् विद्यते ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः असत्यमप्रतिष्ठन्ते जगताहुर्मणीश्वरो अपरस्पर सम्भूतं किमन्यत् कामहैतुकम् ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः यातां दृष्टिमवष्टभ्य निष्ठात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षेयाय जगतो हिताः ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः भारते सहस्रशतमासिकायां संहितायां वैवासिकां श्रीमद्भीष्मपर्वणे श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम ओम नमो भगवते वासुदेवाय स्वाहा वासुदेवाय नमः जय बोलो श्री कृष्ण परमात्मा को जय बोलो श्री कृष्ण परमात्मा को जय बोलो श्री कृष्ण परमात्मा को गीता माता को